ॐ सर्वमङ्गलाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्ते। शरणागतदीनार्तो परित्राणपरायणे सर्वस्यार्थ हरे देवी नारायणी नमस्ते। सृष्टि स्थिति विनाशानां शक्ति भुक्ति सनातनी गुणाश्रयमाये नारायणी नमस्ते। ॐ सर्वबाधाप्रदानां त्रैलोक्य साक्षिकेश्वरी एवं दया करियो तस्मात् वैरिविनाशनं सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमस्ते। ॐ देवी प्रपन्ना हरे प्रसीद प्रसीद मातो जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्व त्वमेश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महेश्वरूपेण यतः स्थितासि अपांसरूपेति स्थितया त्वयित दप्यायते कृष्णमलङ्घविधि। ॐ रोगानुशेषानपहंसि दृष्ट्वा रुष्ट्वा त्वकाम सकलानभीष्टं त्वामाश्रितान्नाभिपन्नरां त्वामाश्रिताह्यं ते ते भयन्ति। नमस्ते भगवत् चण्डिकादेवी समर्पयामि समर्पितमस्तु। ॐ त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः च सखा त्वमेव त्वमेव विद्यां च द्रव्यं त्वमेव त्वमेव सर्वं मम देव देवी त्वमेव सर्वं मम देव देवी। ॐ आवाहनं न जानामि नैव जानामि तरतनं पूजाविधिं न जानामि क्षमस्व परमेश्वरि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि हृदयरचितं मया देवी परिपूर्णं ददास्तु मे।